गणानाहं त्वा गणपतिं ववामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रवन्नोदितश्रीदसादनम् ॐ श्रीमहागणपतये नमः। ॐ नमो भगवते रुद्राय नमस्ते रुद्रमन्यपवतोतैषवे नमः। नमस्ते त्वधन्वने बाहुभ्यामुदते नमः। या तैषु शिवतमा शिवं बभूवते तनोः शिवाधरव्यायातपदया नो रुद्रमडय या ते रुद्रशिवा तनूरघोरापापदृष्टमङ्गलाः ये सेवागुं रुद्राभितो दिक्षुश्रुता सगत्रसो वै संहेटयीमहे असो योपसर्पति नीलग्रीवाभिलोहिताः उदैनं गोपादृशं न दृशन्नुत आर्यः उदैनं विश्वाभूतानि स दृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोऽहङ्केभ्यो करन्नमः प्रमुञ्जधन्वनस्त्वमुभयोर्मृत्युञ्जय य सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये शान्तपतये नमो नमो वृक्षेभ्यः हरिकेशेभ्यः पशूनां पतये नमो नमः सस्सिञ्जराय श्रीमते पथीनां पतये नमो नमो वपुषाय व्याधिने नाना पतये नमो नमो हरिकेशायोपवीतिने बुद्धाना पतये नमो नमो भवस्य हेत्ये जगदा पतये नमो सद्यो मुक्तदा पतये नमो नमो श्रीमद्भ्यो नस्कञ्जरभ्यः प्रकंसाना पतये नमो नमः नीलिने गिरिधराय कुल्लुञ्चाना पतये नमो यद्भ्यो विद्यभ्यस्तवो नमो नमः आशीने यस्तयानेभ्यस्तवो नमो नमः स्वभ्यस्कृष्णीलिने गिरिधराय कुल्लुञ्चाना पतये नमो नमः इषुमध्योदन्वाविभ्यस्तवो नमो नमः आदन्वाने यप्रतिदधानेभ्यस्तवो नमो नमः यत्रमौगणा यत्कुम्मदेभ्यस्तवो नमो नमो गुप्तेभ्यो गुप्तपतिभ्यस्तवो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमो महद्भ्यः क्षुल्लके यस्तवो नमो नमो रतिभ्यो रतेभ्यस्तवो नमो नमो रतेभ्यो रथपतिभ्यस्तवो नमो नमः सेनाभ्यस्तेनानि यस्तवो नमो नमः क्षत्रिभ्यः सङ्ग्रहेत्रभ्यजाबकल्पाय नमो जगन्याय च बुद्धिन्याय च नमस्त्वभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वधान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः सुषेणाय च सुरताय च नमः स्वाध्याय च नीध्याय च नमः सूध्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वच्याय च नमो वर्ष्याय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईड्र्याय च तस्याय च नमो वाप्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्द्रे धानीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः शीर्षाय च पूर्ण्याय च गृह्याय च नमः सत्याय च केशाय च नमः कार्याय च गह्वरेष्ठाय च नमः हृदयाय च निवेद्याय च नमः सव्याय च दस्याय च नमः तुष्टाय च हरित्याय च नमो लोक्याय च लभ्याय च नमो भूव्याय च सूर्याय च नमः पर्ण्याय च पर्णसद्याय च नमो विद्रमाणाय च अभिघ्नते च नमः आक्षिदते च प्रक्षिदते च नमो वक्तिरक्षिभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो क्षीणकेभ्यो नमः निर्हतेभ्यो नमः आमि